हरिः ॐ। प्रसुग्मन्ता धियसानस्य सक्षिणि वरेभिर्वरागुम् अभिषु प्रसीदत। अस्माकमिन्द्र उभयञ्जुजोषति यत् सौम्यस्यान्धसो बुबोधति। अनृक्षरारुभवः सन्तु पन्था येभिः सखायो यन्ति नो वरेयम्। समर्यमा सम्भगो नो निनीयात् सञ्जास्पत्यगुं सुममस्तु देवाः। अभ्रातृघ्नीं वरुणापतिघ्नीं बृहस्पते इन्द्रापुत्रघ्नीं लक्ष्म्यन्तामस्यै सवितुः सुवा। अघोरचक्षुरपतयिनेऽधीशिपा पशुभ्यः सुमनाः सुवर्चाः। जीवसूर्देवकामास्यो नाशन्नो भवद्विपदेशं चतुष्पदे। इदमहं त्वयि प्रतिज्ञलक्ष्मीस्तानि न दिशामि मित्रोऽसि। राष्ट्रभृदस्याचार्या सन्ति। राष्ट्रभृदस्याचार्या सन्ति। राष्ट्रभृदस्याचार्या सन्ति। तीन बार। राष्ट्रभृदस्याचार्या सन्ति। मा त्वद्योषम्। मा त्वद्योषम्। मा त्वद्योषम्। मा त्वद्योषम्। राष्ट्रभृदस्याचार्या सन्ति मा त्वद्योषम्। राष्ट्रभृदस्याचार्या सन्ति मा त्वद्योषम्। राष्ट्रभृदस्याचार्या सन्ति मा त्वद्योषम्। राष्ट्रभृदस्याचार्या सन्ति मा त्वद्योषम्। आपः पादावने जनीः। आपः पादावने जनीः। आपः पादावने जनीः। आपः पादावने जनीः। द्विषन्तं नाशयन्तु मे। द्विषन्तं नाशयन्तु मे। द्विषन्तं नाशयन्तु मे। द्विषन्तं नाशयन्तु मे। आपः पादावने जनीर् वने जनीर्द्विषन्तं नाशयन्तु मे। आपः पादावने जनीर्द्विषन्तं नाशयन्तु मे। आपः पादावने जनीर्द्विषन्तं नाशयन्तु मे। आपः पादावने जनीर्द्विषन्तं नाशयन्तु मे। राष्ट्रभृदस्याचार्या सन्ति मा त्वद्योषम्। आपः पादावने जनीर्द्विषन्तं नाशयन्तु मे। राष्ट्रभृदस्याचार्या सन्ति मा त्वद्योषम्। आपः पादावने जनीर्द्विषन्तं नाशयन्तु मे। राष्ट्रभृदस्याचार्या सन्ति मा त्वद्योषम्। आपः पादावने जनीर्द्विषन्तं नाशयन्तु मे। राष्ट्रभृतस्याचार्या सन्ति मा त्वद्योषम्। आपः पादा वने जनीर्द्विषन्तं नाशयन्तु मे। अस्मिन् कुले ब्रह्मवर्चस्यसानि। अस्मिन् कुले ब्रह्मवर्चस्यसानि। अस्मिन् कुले ब्रह्मवर्चस्यसानि। अस्मिन् कुले ब्रह्मवर्चस्यसानि। मयि महो मयि भगो मयि। मयि महो मयि भगो मयि। ये दीर्घ नहीं होता है। मयि महो मयि भगो मयि। मयि महो मयि भगो मयि। मयि भर्गो मयि यशः। मयि भर्गो मयि यशः। मयि भर्गो मयि यशः। यशः इतना क्यों खींचते हैं वहाँ? मयि भर्गो मयि यशः। मयि भर्गो मयि यशः। मयि महो मयि भगो मयि भर्गो मयि यशः। मयि महो मयि भगो मयि भर्गो मयि यशः। मयि महो मयि भगो मयि भर्गो मयि यशः। सब जगह में ऐसा क्यों उतावल करने का जरूरत नहीं है। हाँ, मयि महो मयि भगो मयि भर्गो मयि यशः। मयीन्द्रियं वीर्यं। मयीन्द्रियं वीर्यं। मयीन्द्रियं वीर्यं। तीन बार। मयीन्द्रियं वीर्यं। मयि महो मयि भगो मयि भर्गो मयि यशः। मयीन्द्रियं वीर्यं। मयि महो मयि भगो मयि भर्गो मयि यशः। मयीन्द्रियं वीर्यं। मयि महो मयि भगो मयि भर्गो मयि यशः। मयीन्द्रियं वीर्यं। राष्ट्रभृतस्य राष्ट्रभृतस्याचार्या सन्धिमात्वद्योषम्। आपः पादावने जनीर्दृशन्तं नाशयन्तु मे। अस्मिन् कुले ब्रह्मवर्चस्यसानि। मयि महो मयि भगो मयि भर्गो मयि यशः। मयीन्द्रियं वीर्यं। राष्ट्रभृतस्याचार्या सन्धिमात्वद्योषम्। आपः पादावने जनीर्दृशन्तं नाशयन्तु मे। अस्मिन् कुले ब्रह्मवर्चस्यसानि। ब्रह्मवर्चस्यसानि। मयि महो मयि भगो मयि भर्गो मयि यशः। मयीन्द्रियं वीर्यम्। आम आगाद्वर्चसा यशसा। आम आगाद्वर्चसा यशसा। आम आगाद्वर्चसा यशसा। आम आगाद्वर्चसा यशसा। सगुं सृजपयसा तेजसा च। सगुं सृजपयसा तेजसा च। सगुं सृजपयसा तेजसा च। सगुं सृजपयसा तेजसा च। आम आगाद्वर्चसा यशसा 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 सगुं सृजपयसा तेजसा च। तम्मा प्रियं प्रजानाम्। तं मा प्रियं प्रजानाम्। तं मा प्रियं प्रजानाम्। तं मा प्रियं प्रजानाम्। कुर्वधिपतिं पशूनाम्। कुर्वधिपतिं पशूनाम्। कुर्वधिपतिं पशूनाम्। कुर्वधिपतिं पशूनाम्। आम आगाद्वर्चसा यशसा सगुं सृज पयसा तेजसा च। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनाम्। आमागाद्वर्चसा यशसा सगुं सृज पयसा तेजसा च। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनाम्। आम आगाद्वर्चसा यशसा सगुं सृज पयसा तेजसा च। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनाम्। राष्ट्रभृतस्याचार्या सन्दीमात्मद्योषम्। आपः पादावने जनीर्द्विषन्तन्नाशयन्तु मे। अस्मिन् कुले ब्रह्मवर्चस्य सानी। मयि महो मयि भगो मयि भर्गो मयि यशः मयीन्द्रियं वीर्यम्। आम आगाद्वर्चसा यशसा सगुं सृज पयसा तेजसा च। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनाम्। विराजोऽसि विराजो दोहमशीया। विराजोऽसि विराजो दोहमशीया। विराजोऽसि विराजो दोहमशीया। विराजोऽसि विराजो दोहमशीया। दोहमशीय मम पद्याय विराजा। दोहमशीय मम पद्याय विराजा। दोहमशीय मम पद्याय विराजा। दोहमशीय मम पद्याय विराजा। विराजोऽसि विराजो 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 दोहमशीय मम पद्याय विराजा। समुद्रं वः प्रहिणोम्यक्षिताः। समुद्रं वः प्रहिणोम्यक्षिताः। समुद्रं वः प्रहिणोम्यक्षिताः। समुद्रं वः प्रहिणोम्यक्षिताः। स्वायोनिमपि गच्छत। स्वायोनिमपि गच्छत। स्वायोनिमपि गच्छत। स्वायोनिमपि गच्छत। समुद्रं वः प्रहिणोम्यक्षिताः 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 स्वायोनिमपि गच्छत। अच्छिद्रः प्रजया भूयासम्। अच्छिद्रः प्रजया भूयासम्। अच्छिद्रः प्रजया भूयासम्। अच्छिद्रः प्रजया भूयासम्। मा परासे छिमत्पयः। मा परासे छिमत्पयः। मा परासे छिमत्पयः। मा परासे छिमत्पयः। अच्छिद्रः प्रजया भूयासं मा परासे छिमत्पयः। अच्छिद्रः प्रजया भूयासं मा परासे छिमत्पयः। अच्छिद्रप्रजया भूया सम्मापरासे मत्पयः। अच्छिद्रः प्रजया भूया सम्मापरासे चिमत्पयः। विराजोऽसि विराजो दोहमसि ह्यमहपद्याय विराजा। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनां। विराजोऽसि विराजो दोहमसि ह्यमहपद्याय विराजा। समुद्रं वः प्रहिणोम्यक्षितास्वां योनिमपि गच्छत। अच्छिद्रः प्रजया भूया सम्मापरासे चिमत्पयः। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनां। विराजोऽसि विराजो दोहमसि यमभपद्याय विराजा। समुद्रं वः प्रहिणोम्यक्षितास्वां योनिमपि गच्छत। अच्छिद्रः प्रजया भूया सम्मापरासे चिमत्पयः। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनां। विराजोऽसि विराजो दोहमसि यमभपद्याय विराजा। समुद्रं वः प्रहिणोम्यक्षितास्वां योनिमपि गच्छत। अच्छिद्रः प्रजया भूया सम्मापरासे चिमत्पयः। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनां। विराजोऽसि विराजो दोहमसि यमभपद्याय विराजा। समुद्रं वः प्रहिणोम्यक्षितास्वां योनिमपि गच्छत्। अच्छिद्रः प्रजया भूया सम्मापरासे चिमत्पयः। राष्ट्रभृतस्याचार्या सन्धिमात्वद्योषम् आपः पादावने जनीर्द्विषन्तन्नाशयन्तु मे। अस्मिन् कुले ब्रह्मवर्चस्य सानी मयि महो मयि भगो मयि भर्गो मयि यशः मयीन्द्रियं वीर्यम् आमागाद्वर्चसा यशसा सगुंसुजपयसा तेजसा च। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनां। विराजोऽसि विराजो दोहमसि यममपद्याय विराजा। समुद्रं वः प्रहिणोम्यक्षितास्वां योनिमपि गच्छत। अच्छिद्रः प्रजया भूया सम्मापरासे चिमत्पयः। राष्ट्रभृतस्याचार्या सन्धिमात्वद्योषम् आपः पादावने जनीर्द्विषन्तन्नाशयन्तु मे। अस्मिन् कुले ब्रह्मवर्चस्य सानी मयि महो मयि भगो मयि भर्गो मयि यशः मयीन्द्रियं वीर्यम् आमागाद्वर्चसा यशसा सगुंसृजपयसा तेजसा च। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनां। विराजोऽसि विराजो दोहमसि यमभपद्याय विराजा। समुद्रं वः प्रहिणोम्यक्षितास्वां योनिमपि गच्छत्। अभिगच्छत। अच्छिद्रः प्रजया भूया सम्मापरासे चिमत्पयः। त्रय्यै विद्यायै यशोऽसि। त्रय्यै विद्यायै यशोऽसि। त्रय्यै विद्यायै यशोऽसि। त्रय्यै विद्यायै यशोऽसि। यशसो यशोऽसि ब्रह्मणो दीप्तिरसि। यशसो यशोऽसि ब्रह्मणो दीप्तिरसि। यशसो यशोऽसि ब्रह्मणो दीप्तिरसि। यशसो यशोऽसि ब्रह्मणो दीप्तिरसि। त्रय्यै विद्यायै यशोऽसि। यशसो यशोऽसि ब्रह्मणो दीप्तिरसि। त्रय्यै विद्यायै यशोऽसि। यशसो यशोऽसि ब्रह्मणो दीप्तिरसि। त्रय्यै विद्यायै यशोऽसि। यशसो यशोऽसि ब्रह्मणो दीप्तिरसि। त्रय्यै विद्यायै यशोऽसि यशसो यशोऽसि ब्रह्मणो दीप्तिरसि। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनां। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनां। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनां। त्रय्यै विद्यायै यशोऽसि यशसो यशोऽसि ब्रह्मणो दीप्तिरसि। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनाम्। नेष्टाविद्धं कृन्तामि याते घोरा। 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 तनूस्तयातामाविषयोः। तनूस्तयातामाविषया। तामाविषया। तनूस्तयातामाविषया। तनूस्तयातामाविषया। तामाविषयोऽस्मान् द्वेष्टि। तामाविषयोऽस्मान् द्वेष्टि। तामाविषयोऽस्मान् द्वेष्टि। तामाविषयोऽस्मान् द्वेष्टि। नेष्टाविद्धं कृन्तामि याते घोरा तनूस्तया तामाविषयोऽस्मान् द्वेष्टि यं च वयं दृष्मः। नेष्टाविद्धं कृन्तामि याते घोरा तनूस्तया तामाविषयोऽस्मान् द्वेष्टि यं च वयं दृष्मः। नेष्टाविद्धं कृन्तामि याते घोरा तनूस्तया तामाविषयोऽस्मान् द्वेष्टि यं च वयं द्विष्मः। तामाविषय तमाविषय। तनूस्तया तमाविषयो सही। नेष्टाविद्धं कृन्तामि याते घोरा तनूस्तया तमाविषयोऽस्मान् द्वेष्टि यं च वयं द्विष्मः। त्रय्यै विद्यायै यशोऽसि यशसो यशोऽसि ब्रह्मणो दीप्तिरसि। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनां। नेष्टाविद्धं कृन्तामि घोरा तनूस्तया तामाविषयोऽस्मान् द्वेष्टि यं च वयं द्विष्मः। यन्मधुनो मधव्यं। यन्मधुनो मधव्यं। यन्मधुनो मधव्यं। यन्मधुनो मधव्यं। परममन्नाद्यं वीर्यं। परममन्नाद्यं वीर्यं। परममन्नाद्यं वीर्यं। परममन्नाद्यं वीर्यं। यन्मधुनो मधव्यं परममन्नाद्यं वीर्यं। यन्मधुनो मधव्यं परममन्नाद्यं वीर्यं। यन्मधुनो मधव्यं परममन्नाद्यं वीर्यं। तेनाहं मधुनो मधव्येन। तेनाहं मधुनो मधव्येन। तेनाहं मधुनो मधव्येन। तेनाहं मधुनो मधव्येन। परमेणान्नाद्येन वीर्येण। परमेणान्नाद्येन वीर्येण। परमेणान्नाद्येन वीर्येण। परमेणान्नाद्येन वीर्येण। परमोऽन्नादो मधव्योऽसानि। परमोऽन्नादो मधव्योऽसानि। परमोऽन्नादो मधव्योऽसानि। परमोऽन्नादो मधव्योऽसानि। तेनाहं मधुनो मधव्येन परमेणान्नाद्येन वीर्येण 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 परमोऽन्नादो मधव्योऽसानि। यन्मधुनो मधव्यं परममन्नाद्यं वीर्यं तेनाहं मधुनो मधव्येन परमेणान्नाद्येन वीर्येण परमोऽन्नादो मधव्योऽसानि। यन्मधुनो मधव्यं परममन्नाद्यं वीर्यं तेनाहं मधुनो मधव्येन परमेणान्नाद्येन वीर्येण परमोऽन्नादो मधव्योऽसानि। यन्मधुनो मधव्यं परममन्नाद्यं वीर्यं तेनाहं मधुनो मधव्येन परमेणान्नाद्येन वीर्येण परमोऽन्नादो मधव्योऽसानि। यन्मधुनो मधव्यं त्रय्यै विद्यायै यशोऽसि यशोऽसि यशसो यशोऽसि ब्रह्मणो दीप्तिरसि। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनां नेष्टाभिद्धं कृन्तामि याते घोरा तनूस्तया तमाविशयोऽस्मान् द्वेष्टियं च वयं द्विष्मः। यन्मधुनो मधव्यं परममन्नाद्यं वीर्यं तेनाहं मधुनो मधव्येन परमेणान्नाद्येन वीर्येण परमोऽन्नादो मधव्योऽसानि। गौरस्य पहत पाप्मा। गौरस्य पहत पाप्मा। गौरस्य पहत पाप्मा। गौरस्य पहत पाप्मा। अपपाप्मानम् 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 अपपाप्मानम्। गौरस्य पहत पाप्मा पपाप्मानम्। गौरस्य पहत पाप्मा पपाप्मानम्। गौरस्य पहत पाप्मा पपाप्मानम्। गौरस्य पहत पाप्मा पपाप्मानम्। नुदमम चामुष्य च। नुदमम चामुष्य च। नुदमम चामुष्य च। नुदमम चामुष्य च। गौरस्य पहत पाप्मा पपाप्मानं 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 नुदमम चामुष्य च। अग्निः प्रथमः प्राश्नातु। अग्निः प्रथमः प्राश्नातु। अग्निः प्रथमः प्राश्नातु। अग्निः प्रथमः प्राश्नातु। प्राश्नातु स हि वेद यथा हविः। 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 अग्निः प्रथमः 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 प्राश्नातु स हि वेद यथा हविः। गौरस्य पहत पाप्मापपाप्मानन्नुदमपचामुष्य च। अग्निः प्रथमः प्राश्नातु स हि वेद यथा हविः। गौरस्य पहत पाप्मापपाप्मानन्नुदमपचामुष्य च। अग्निः प्रथमः प्राश्नातु स हि वेद यथा हविः। गौरस्य पहत पाप्मापपाप्मानन्नुदमपचामुष्य च। अग्निः प्रथमः प्राश्नातु स हि वेद यथा हविः। गौरस्य पहत पाप्मापपाप्मानन्नुदमपचामुष्य विद्यायै यशोऽसि यशसा यशोऽसि ब्रह्मणो दीप्तिरसि। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनां नेष्टाविद्धं कृन्तामि या ते घोरा तनूस्तया तमाविषयोऽस्मान् द्वेष्टियं च वयं द्विष्मः। यन्मधुनो मधव्यं परममन्नाद्यं वीर्यम् तेनाहं मधुनो मधव्येन परमेणान्नाद्येन वीर्येण परमोन्नादो मधव्योऽसानि। गौरस्य पहत पाप्मापपाप्मानन्नुदमपचामुष्य च। अग्निः प्रथमः प्राश्नातु स हि वेद यथा हविः। अरिष्टमस्माकं कृणोत्वसौ। अरिष्टमस्माकं कृणोत्वसौ। अरिष्टमस्माकं कृणोत्वसौ। अरिष्टमस्माकं कृणोत्वसौ। ब्राह्मणो ब्राह्मणेषु। ब्राह्मणो ब्राह्मणेषु। ब्राह्मणो ब्राह्मणेषु। ब्राह्मणो ब्राह्मणेषु। अग्निः प्रथमः प्राश्नातु स हि वेद यथा हविः। अरिष्टमस्माकं कृणोत्वसौ ब्राह्मणो ब्राह्मणेषु। अग्निः प्रथमः प्राश्नातु स हि वेद यथा हविः। अरिष्टमस्माकं कृणोत्वसौ ब्राह्मणो ब्राह्मणेषु। अग्निः प्रथमः प्राश्नातु स हि वेद यथा हविः। अरिष्टमस्माकं कृणोत्वसौ ब्राह्मणो ब्राह्मणेषु। गौर्धेनुभव्या माता रुद्राणाम्। गौर्धेनुभव्या माता रुद्राणाम्। गौर्धेनुभव्या माता रुद्राणाम्। गौर्धेनुभव्या माता रुद्राणाम्। भूतगुंसा विराट् तन्माक्षायी। भूतगुंसा विराट् तन्माक्षायी। भूतगुंसा विराट् तन्माक्षायी। भूतगुंसा विराट् तन्माक्षायी। तन्मेषीय तन्म ऊर्जं धाः। तन्मेषीय तन्म ऊर्जं धाः। तन्मेषीय तन्म ऊर्जं धाः। तन्मेषीय तन्म ऊर्जं धाः। भूतगुंसा विराट्। ॐ कल्पयत। ॐ कल्पयत। ॐ कल्पयत। ॐ कल्पयत। भूतगुंसा विराट् तन्माक्षाहि तन्मे तन्मे शीह तन्म ऊर्जं धाः। ॐ कल्पयत। भूतगुंसा विराट् तन्माक्षाहि तन्मे श्रिय तन्मे शीह तन्म ऊर्जं धाः। ॐ कल्पयत। भूतगुंसा विराट् तन्माक्षाहि तन्मे शीय तन्म ऊर्जं धाः। ॐ कल्पयत। भूतगुंसा विराट् तन्माक्षाहि तन्मे शीय तन्म ऊर्जं धाः। ॐ कल्पयत। यन्मधुनो मधव्यं परममन्नाद्यं वीर्यं तेनाहं मधुनो मधव्येन परमेणान्नाद्येन वीर्येण परमोन्नादो मधव्योऽसानि। गौरस्य पहत पाप्मापपाप्मानं नुधमम च अमुष्य च। अग्निः प्रथमः प्राश्नातु स हि वेद यथा हविः। अरिष्टमस्माकं कृणोत्वसौ ब्राह्मणो ब्राह्मणेषु। गौर्धेनुभव्या माता रुद्राणां। भूतगुंसा विराट् तन्माक्षाहि तन्मे शीह तन्म ऊर्जं धाः। ॐ कल्पयत। यन्मधुनो मधव्यं परममन्नाद्यं वीर्यं तेनाहं मधुनो मधव्येन परमेणान्नाद्येन वीर्येण परमे ओन्नादो मधव्योऽसानि। गौरस्य पहत पाप्मापपाप्मानं नुदमम चामुष्य च। अग्निः प्रथमः प्राश्नातु स हि वेद यथा हविः। अरिष्टमस्माकं कृणोत्वसौ ब्राह्मणो ब्राह्मणेषु। गौर्धेनुभव्या माता रुद्राणां। भूतगुंसा विराट् तन्माक्षाहि तन्मे शीय तन्म ऊर्जं धाः। ॐ कल्पयत। कल्पयता। कल्पयत। त्रय्यै विद्यायै यशोऽसि यशसो यशोऽसि ब्रह्मणो दीप्तिरसि। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनां। नेष्टा विद्धं कृन्तामि या ते घोरा तनूस्तया विशयो ओस्मान् द्वेष्ट्रियं च भयं द्विष्मः। यन्मधुनो मधव्यं परममन्नाद्यं वीर्यं तेनाहं मधुनो मधव्येन परमेणान्नाद्येन वीर्येण परमोन्नादो मधव्योऽसानि। गौरस्य वहद पाप्मापपाप्मानं नुधमज च। अग्निः प्रथमं प्राश्नातु स हि देव यथा हविः। अरिष्टमस्माकं कृणोत्वसौ ब्राह्मणो ब्राह्मणेषु। गौर्धेनुभव्या माता रुद्राणां। भूतगुंसा विराट् तन्माक्षाहि तन्मे शीय तन्म ऊर्जं धाः। ॐ कल्पयत। कल्पयत। कल्पयता। कल्पयता। राष्ट्रभृतस्याचार्या सन्दीमा त्वद्योषम् आपः पादावने जनीर्द्विषन्तं नाशयन्तु मे। अस्मिन् कुले ब्रह्मवर्चस्य सानी मयि महो मयि भगो मयि भर्गो मयि यशः मयीन्द्रियं वीर्यम् आमागाद्वर्चसा यशसा सगुं सुजपयसा तेजसा च तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनां विराजोऽसि विराजो दोहमशीयमभपद्याय विराज। समुद्रं वः प्रहिणोम्यक्षिता स्वां योनिमपि गच्छत। अच्छिद्रः प्रजया भूया सम्मापरासेचिमत्पयः। त्रय्यै विद्यायै यशोऽसि यशसो यशोऽसि ब्रह्मणो दीप्तिरसि। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनां नेष्टाविद्धं कृन्तामि या ते घोरा तनूस्तया विषयोऽस्मान् द्वेष्टियं च वयं द्विष्मः। यन्मधुनो मधव्यं परममन्नाद्यं वीर्यम् तेनाहं मधुनो मधव्येन परमेणान्नाद्येन वीर्येण परमोन्नादो मधव्योऽसानि। गौरस्य वहद पाप्मापपाप्मानं रमयममुष्य च अग्निः प्रथमं प्राश्नातु स हि वेद यथा हविः। अरिष्टमस्माकं गृणोत्वसौ ब्राह्मणो ब्राह्मणेषु। गौर्धेनुभव्या माता रुद्राणां भूतगुंसा विराट् तन्माक्षाहि तन्मे शीय तन्म ऊर्जन्धाः। ॐ कल्पयता। हरिः ॐ।